सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं 4வது स्कन्दम् अथ सप्तदशोऽध्यायः। मैत्रेय उवाच एवं स भगवान् वैन्यः यापितो गुणकर्मभिः चन्दयामास तान् कामैः प्रतिपूज्याभिनन्द्य च ब्राह्मण प्रमुखान् वर्णान् वृद्ध्यामात्य पुरोदसः पौराञ्जानपदान् श्रेणीः प्रकृतिः समपूजयत्। विदुर उवाच तस्माद्दधार घोरूपं दरित्री बहुरूपिणी यां दुदोह पृतुस्तत्र को वत्सो दोहनं च किं प्रकृत्या विषमा देवी कृता तेन समाकतं तस्य मेध्यं हयं देवः कस्य हेतोरपाहरत्। सनन्द कुमारात् भगवतो ब्रह्मन् ब्रह्मविदुत्तमात् लब्ध्वा ज्ञानं स विज्ञानं राजर्षिः कां गतिं गतः। यच्चान्यदपि कृष्णस्य भगवान् भगवतः प्रभोः श्रवसुश्रवसः पुण्यं पूर्वदेहकथाश्रयं भक्ताय मे अनुरक्ताय तव चाधोक्षजस्य च वक्तुमर्हसि यो दुह्यते वैन्यरूपेण गाम्यि मां। सूत उवाच चोदितो विदुरेणैवं वासुदेवकथां प्रति प्रशस्य तं प्रीतमना मैत्रेयः प्रत्यभाषत। मैत्रेय उवाच यथाभिषिक्तः पृथुरङ्गविप्रैः आमन्त्रितो जनतायाश्च पालक प्रजानिरन्ये क्षितिपृष्ठयेत्य क्षुत्क्षामदेहाः पतिमभ्यवोचन् वयं राजञ्जाटरेणाभितप्ताः यथाग्निना कोटरस्तेन वृक्षाः त्वामध्ययाता शरणं शरण्यं यस्तादितो वृत्तिकरः पतिर्नः तन्नो भवान् ईहतुरातवेन्नं क्षुधार्धितानां नरदेवदेव यावन्ननक्ष्यामः उज्जितोर्जा वार्तापतिस्त्वं किल लोकपालः। मैत्रेय उवाच पृथुः प्रजानां करुणं निशम्य परिदेवितं दीर्घं दध्यौ कुरु श्रेष्ठ निमित्तं सोऽन्वपद्यत इति व्यवसितो बुद्ध्या प्रगृहीत शरासनः सन्धधे विशिखं भूमेः क्रुद्धस्त्रिपुरः यथा प्रवेपमाना धरणी निशां योदायुधं च तं गौहुः सत्यपाद्रवद्भीता मृगीव मृगयुद्धृतां तामन्वधावत्तद्वैन्यः कुपितोऽत्यरुणीक्षणः शरं धनुषि सन्धाय यत्र यत्र पलायते सा दिशो विदिशो देवी रोदसी चान्तरं तयोः धावन्ती तत्र तत्रैनं ददर्शानोद्यदायुधं लोकेनाविन्दत त्राणं वैन्यान् मृत्योरिव प्रजाः त्रस्ता तथा निववृति हृदयेन विधूयता उवाच च महाभागं धर्मज्ञापन्नवत्सल त्राहि मामपि भूतानां पालने वास्तितो भवान् सत्वं जिगांससे कस्माद् दीनामकृतकिल्बिषाम् अहनिष्यत् कथं योषां धर्मज्ञ इति यो मतः प्रहरन्ति न वै स्त्रीषु कृतागः स्वपि जन्तवः किमुत त्विद्विधा राजन् करुणाधीनवत्सलाः मां विपाट्या जरां नावं यत्र विश्वं प्रतिष्ठितम् आत्मानं च प्रजाश्चेमाः कथम् अम्बसि धास्यसि। ऋतुर्उवाच वसुदे त्वां वदिष्यामि मच्चासनपराङ्मुखीं भागं बर्हिषि या वृङ्क्ते न
तनोति च नो वसु यवसं जज्ञनुदिनं नैव दोग्ध्यौधसंपयः तस्याम् एवं हि दुष्टायां दण्डो नात्र न शस्यते त्वं कल्वोषधिबीजानि प्राक् सृष्टानि स्वयंभुवा न मुञ्जस्यात्मरुद्धानि मामवज्ञाय मन्दधीः अमूषां क्षुत्परीतानाम् आर्तानां परिदेवितं शमयिष्यामि मद्भानैः भिन्नायास्तव मेधसा पुमान् योषिधुतक्लेभ आत्मसम्भावनोधमः भूतेषु निरनुक्रोशो नृपाणां तद्वधो वदः त्वां स्तब्धां दुर्मदां नीत्वा मायाघां तिलशरैः आत्मयोगबलेनेमा धारयिष्याम्यहं प्रजाः एवं मन्युमयीं मूर्तिं कृतान्तम् इव बिभ्रतं प्रणता भ्राञ्जलिर्प्राह मही सञ्जातवेपतुः दरोवाच नमः परस्मै पुरुषाय मायया विन्यस्तनानातनवे गुणात्मनि नमः स्वरूपानुभवेन निर्धुत द्रव्यक्रियाकारक विभ्रमोर्मये येनाहमात्मायतनं विनिर्मिता दात्रा यतोऽयं गुणसर्गसङ्ग्रहः स एव मां हन्तुमुदायुधस्वराड् उपस्थितोऽन्यं शरणं कमाश्रये य एतद्धाधावसृजच्छराचरं त्वमाययात्माश्रयया वितर्क्यया तयैव सोऽयं किल गोप्तुमुद्यतः कथं नु मां धर्मपरो जिघांसति यः एतद् आदौ असृजच्चराचरं स्वमायया आत्मा श्रयया अवितर्क्यया नूनं पदेशस्य समीहितं जनैः तन्मायया दुर्जयया कृतात्मभिः न लक्ष्यते यस्त्वाघरोधकारयद् योऽनेक एकः परतश्च ईश्वरः सर्गादियोऽस्यानुरुणद्भिशक्तिभिः द्रव्यक्रियाकारकचेतनात्मभिः तस्मै समुन्नद्धनिरुद्धशक्तये नमः परस्मै पुरुषाय वेदसे स वै भवानात्मविनिर्मितं जगद् भूतेन्द्रियान्तःकरणात्मकं विभो संस्थापयिष्यन्नजमाम्रसातलाद् अभ्युज्जहाराम्बसादिसूकरः अपाम्वुपस्थे मयि नाव्यवस्थिताः प्रजा भवानध्यरिरक्षिषुः किल स वीरमूर्तिः समबुद्धराधरो यो मां पयस्युग्रशरो जिघांसति नूनं जनैरीहितं ईश्वराणाम् अस्मद्विधैस्तद्गुणसर्गमायया न ज्ञायते मोहितचित्तवर्त्मभिः तेभ्यो नमो वीरयशस्करेभ्यः ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ऋतुविजये धरित्री निग्रहो नाम सप्तदशोऽध्यायः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।